प्यारे भक्तों, आज बुधवार का दिन गौरी पुत्र भगवान गणेश जी का दिन है। आज गजानन महाराज की पूजा अर्चना करना विशेष फलदायी होता है। प्यारे भक्तों, हमारे सनातन धर्म में गणेश जी को सभी देवी देवताओं में प्रथम पूजनीय माना गया है। किसी भी पूजा अनुष्ठान, किसी भी मांगलिक कार्य को करने से पहले भगवान गणेश जी का आवाहन किया जाता है। साथ ही गणेश जी से यह प्रार्थना की जाती है कि हे गजानन महाराज, हमारे इस कार्य में कोई भी विघ्न बाधा न आए, हमारा यह कार्य निर्विघ्न सफलतापूर्वक संपन्न हो। प्यारे भक्तों, गणेश जी को विघ्नहर्ता व मंगलकर्ता भी कहा गया है। यानी जो भक्त गणेश जी की पूजा अर्चना करता है उसके घर में कभी भी कोई अमंगल नहीं होता है, उसके घर में हमेशा मंगल ही मंगल होता है। प्यारे भक्तों, ऐसी मान्यता है कि गणेश जी के भक्तों के ऊपर कभी कोई कष्ट नहीं आता है। भक्त के ऊपर कष्ट आने से पहले ही गजानन महाराज भक्त के कष्ट दूर कर देते हैं। अगर आप अपने जीवन में धन दौलत, मान सम्मान, बुद्धि विवेक, पद प्रतिष्ठा, सुख समृद्धि चाहते हैं तो आपको गणेश जी के इस महामंत्र का प्रतिदिन 108 बार जाप या श्रवण अवश्य करना चाहिए। गणेश जी का यह महामंत्र अत्यंत शक्तिशाली है। यह महामंत्र बहुत जल्दी अपना प्रभाव दर्शाता है। गणेश जी अपने भक्त को वह सब कुछ प्रदान करते हैं जिसके आप हकदार हैं। गणेश जी की भक्ति करने वाला भक्त जब तक इस पृथ्वी लोक में रहता है तब तक सभी भौतिक सुखों को भोगता है, अंत में स्वर्ग लोक को प्राप्त होता है। प्यारे भक्तों, आइए गणेश जी के इस महामंत्र को कम से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक छोटा सा निवेदन है, वीडियो पसंद आए तो दिल से एक लाइक करिएगा और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र का ज्ञान को सब्सक्राइब करके कमेंट में जय गजानन महाराज जरूर लिखें। प्यारे भक्तों, मंत्र इस प्रकार है। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय सांख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्। अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय साङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः।